Namaskaram. Many problems, one solution. Sri Vishnu Sahasranama Stotram, a humble attempt to recite sacred verses, seeking forgiveness from the Supreme for any mistakes. Sri Vishnu Sahasranam, a most powerful and a sacred stotra. It's a mantra and it's a collection of 1000 names of Lord Vishnu, the supreme authority. So, with the love and devotion, let's start Sri Vishnu Sahasranama Stotram. Sri Vishnave Paramatmane Namaha. अथ श्री विष्णु सहस्रनाम स्तोत्रम। ओम नमो भगवते वासुदेवाय सच्चिदानंद रूपाय क्लिष्टक्लष्टकर्मणे नमो वेदांत वेदाय गुरवे बुद्धिसाखिणे कृष्णदापायनं व्यासं सर्वलोकहितरतं देवाभास्करं वंदे समनिदमुनिं सहस्रमूर्ते पुरुषोत्तमस्य सहस्रनेत्रापादभ्यो सहस्रनाम्नां स्तवनं प्रशस्तं निरुच्यते जन्मजरादिशान्त्यो जस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभु विष्णवे नमः। समस्तभूतनामादिभूताय प्रभृते अनेकरूपरूपाय विष्णवे प्रभु विष्णवे ऋष्यादिना सह। ओम अस्य श्री विष्णु सहस्रनाम स्तोत्रमन्त्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप् छन्दः सर्वशक्तिमान् परमात्मा देवता अमृतान् भवो भानुरिति बीजं देवकीनन्दन षष्टिशक्तिः शङ्खमुन्दकी किलकम् उद्भव केवणो देव इति परममन्त्रः। श्री भगवान् चरणाबिन्दौ प्राप्ते विनियोगः। करन्यासः। ओम विषादिशान्तं नाम सुदं अंगुष्ठाभ्यां नमः। ओम विषादन्त नाम सुदं तर्जनीभ्यां स्वाहा। विरादिशान्त नाम सुदं मध्यमां षट् श्रीवत्सवख्यातवनाथ नाम सुदं करतालकपष्टभ्यां पट। अंगन्यासः। ओम विषादिशान्तं हृदयाय नमः। शान्तान्तं नाम सुदं श्री श्री स्वाहा। विरादिशान्त नाम सुदं शिखाय भौषट् श्रीवत्सवख्याति सुवर्ण दन्तं कवचाय हुं। अख्यो भ्यादि सर्वपर्णायुध नाम सुदं करतालकपष्टभ्यां फट। ध्यानम्। ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये दासां वसिष्ठतारं शक्तिपुत्रमस्त्रं पराशरमतं वन्दे सुगतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वसिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वविष्णवे। जम सेवा संपासते सेवैति ब्रह्मेति वेदान्तिनो बौद्धा बुद्ध उटी प्रमाण पाटवः कतेति न्यायिकाः अर्थनाथ जनसकात् कर्मेति मीमांसिकाः सोऽं विवदातु वञ्चितफलं त्रिलोकनाथ हरिः। श्रुतां धर्मसस्येन पवनानि च सर्वशः। युधिष्ठिरः शान्तनवं पुनरेवासत। युधिष्ठिरोवाच किमेकं दैवतं लोके किमापकं परायणं तवन्तं कं कमचान्तः प्राप्नुयान्तं शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः की जपन् मुच्यते जन्म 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 संसारबन्धनात्। श्रीविष्णुवाच जगत्प्रभुं देवमनन्तं पुरुषोत्तमं सुवनसानसपुरुषः सदुदितः त्वमेव तार्चयन्तं भक्त्या पुरुषनव्यं ध्यायान् सवन्वासस्य जजमानस्य एव च। अनादिनन्दं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं तव नित्यं सर्वदुःखादिगो भवेत्। ब्राह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवम्। एष मे सर्वधर्माणां धर्माधिगतमो मतः यद्भक्त्या पुण्डरीकाख्यं सवरच सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महत् परमं यो परायणं। पवित्राणां पवित्रं यो मङ्गलां च मङ्गलं देवतं देवतानां च भूतानां यो पिता। यतः सर्वाणि भूतानि भवन्तानि गगमे यस्मिन् प्रलयजान्ति पुनरेव योगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुनामसहस्रं मे शृणु पापमहापं। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगतानि तानि वक्ष्यामि भूतये। ऋषिनामसहस्रस्य वेदव्यास महामुनिः छन्दोनुस्तप तथा देवो भगवान् देवकीसुतः अमृताम्बो द्विजं शक्ति देवकीनन्दनः त्रिसामा उदयं तस्य शान्तार्थी निजते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैतान्तं नमामि पुरुषोत्तमम्। ओम अस्य श्री विष्णु दिव्य सहस्रनाम स्तोत्र महामंत्रस्य श्री वेदव्यास भगवान् ऋषि अनुष्टुप् छन्दः श्री महाविष्णुः परमात्मा श्रीनारायण देवता अम्भवानृति बीजं देवकीनन्दन श्रीशक्तिः उद्भवकवणो देव इति परममन्त्रः। शङ्खभुन्दकी चक्रितिकिलकं शङ्खध्वन्नगदाधरत्याहस्तं तथाङ्गपाणिरक्ष्यभ्यो नेत्रं त्रिसां सामगसमेति कवचम् आनन्दं परं ब्रह्मेति योनिः ऋतुसदर्शनकाल इति दिग्बन्धः। श्रीविश्वरूप इति ध्यानम्। श्री महाविष्णुपत्यार्थे सहस्रनाम जपे विनियोगः। ध्यानं क्षीरोद्वत्प्रदेशे शुचिमुनिविलसत्शोकति मुक्तिकानां मालाप्रस्थस्फटिकाभ्यै मुक्तेकमताङ्गः शुभ्रैरभ्रैद्रभ्रैरुचिविरचितैः मुक्तप्योसवत्सै आनन्दिनो पुनर्गदा शङ्खपाणिमुकुन्दः भूपादौ यस्य नाभिदशचन्द्रसूर्य च नेत्रे कर्णावासः शिरोः द्विखभिदहनो यस्य वास्तवोद्बुधैः अन्तस्तं यस्य विश्वं सुरनखगो भोगिगन्धर्वदैत्यं चित्रं रमते तं त्रिभुवनसं विष्णुमीशं नमामि। ओम नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयोगिविधानगम्यं वन्दे विष्णुभवहरं सर्वलोकैकनाथं। मेघश्यामं पीतकोशवासं श्रीवत्साङ्कुशवासृतं पुण्यपेतं पुण्डरीकायताख्यं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानाम् आदिभूताय प्रभुते अनेकरूपरूपाय विष्णवे प्रभुविष्णवे। सशङ्खचक्रं सकिटकुण्डलं सपितवस्त्रं सस्यरं संहारवस्तकोस्त्रमिश्रं नमामि श्रीविष्णुं शिरसा चतुर्भुजं। छायां परिजातस्य हेमसिंहानोपरि असीनमं श्याममातङ्कानकुतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामां सहितं कृष्णमाश्रये। अथ श्रीविष्णुसहस्रनामस्तोत्रम्। ॐ विश्वं विष्णु वसत्कारो भूतभवद्भवत्प्रभु भूतभूतभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षिक्षेत्रः एव च योगयोगविदानेता प्रधानपुरुषेश्वर श्रीमान् केशव पुरुषोत्तमः सर्वशिवः स्थानमुतानि व्ययः सम्भवो भवनभर्ता प्रभाव प्रभुरीश्वरः स्वयंभुजो शम्भुरादित्यः पुष्पराख्यः महाश्वनः अनाधिनो धाता विधाता धातुत्तमः अप्रमेयो ऋषिकेश पद्मनाभ प्रभु विश्वकर्मा मनुष्यस्तविरोध्रुवः अग्र शाश्वत कृष्ण लोहिताख्य प्रतार्दनः प्रभुचिधामं पवित्रं मंगलं परम्। ईशानः प्राणद प्राणजश्रेष्ठ प्रजापतिः हिरण्यगर्भो माधव मधुसूदनः ईश्वर विक्रमी धन्य मेधा विक्रमक्रमः अनुत्तम दुरारस्य कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रभावः अह संवत्सरो व्याळ प्रत्यय सर्वदर्शनः अजः सर्वेश्वरः सिद्ध सिद्धि सर्वादुचितः कुसमयात्मा सर्वयोगो विनिश्रुतः वसु वसुमना सत्य समानता समित समाः अमोघ पुण्डरीकाख्य भूषकर्मा भूषाकृतिः रुद्रबहुशिरा विभु विश्वयोनि शुचिस्रवाः अमृतः शाश्वतः सानुवर महातपाः सर्वगः सर्वविभूषणो जनार्दनः वेदो वेदांगो वेदोंगो वेदवित् कविः लोकाध्यक्ष सुराध्यक्ष धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्भा चतुर्भुजः भाजीभोजनं भोक्ता सहि जगदिजः अनोघ विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः पांशुमगशुचिसृजितः अतीन्द्रः संग्रहः सर्गो धुतात्मा नियमो यमः वैद्यो वैद्य सदा योगी विरहा माधव मधुः अतीन्द्रियो महामायो महाश्चाहो महाबलः महाबुद्धिर्महाबृजुर्महाशक्ति महादुतिः अनिर्देश्य वपु श्रीमान् मयात्मा महाद्रिभुक् महेश्वासो महिर्भर्ता श्रीनिवासतांगतिः अनिरुद्ध पुरानंद गोविंद गोविंदापतिः मरीचिदनो मनो हंसः सुवर्णो भुजगुत्तमः हिरण्यनाभसुतपाः पद्मनाभजापतिः अमृतः सर्वदुःखसिंहः शान्तता सन्धिमान् स्थिरः अजदुर्मसुनो विश्वतात्मा सुरारिहाम् गुरु गुरु तमोधाम सत्य सत्य पराक्रमः निमिष निमिषोऽग्नि वाचस्पतिहृदः अग्रणिकर्मणि श्रीमान् नायो नेता समीरणः सहस्रमुता विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनभूतात्मा संवृतः संवर्धनः अह संवर्तको वह्नि नलो धरणीधरः सुप्रसादवसनात्मा विश्वदुग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुजनो नारायणरः असंख्यमयात्मा विशिष्टः शिष्टगुच्छिचिः सिद्धिदः सिद्धिसङ्कल्पः सिद्धिदः सिद्धिसाधनः भुसै भुसवो विष्णुभुषपरबाभुषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुज दुर्धरो वाग्नि महेन्द्रो वसुधवसुः नैकरूप बहुद्रूप शिविष्टप्रकाशनः ओजस्तेजो दुतिधरः प्रकाशात्मा प्रतापनः रुद्रस्वसाखिरो मन्त्रसभास्करदुतिः अन्धवो भानु सचबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः बुद्धभवन्नाथः पवनपावनलः कामः कामकुत्कान्त कामप्रदप्रभुः यगादिकुत् युगवर्तो नैको मायो महासनः अदृश्यव्यक्तरूपः इष्टविशिष्ट शिखण्डेन सौभुषः क्रोधः क्रोधकुत्कर्ता विश्वबाहुमयिधरः अच्युतः प्रतिधः प्राणदवासवानुजः अपानिधयो पद्मथनः प्रतिष्ठितः स्कन्दधनुर्धुर्यवरदो वायुवाहनः वासुदेव बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारस्तारसुरः सौरिजनेश्वरः अनुकूलः शतावर्ती पद्मी पद्मनिवेक्षणः। पद्मनाभरख्यो पद्मगर्भः शरीरभूत महद्रुद्रभूतात्मा महख्यगरुडध्वजः अतुलः सर्वो भीमः समङ्गहर्भरिः सर्वलक्षणलक्षणो लक्ष्मीमान् समितिञ्जयः विख्यरो रोहितमार्गो हेतु दामोदरसः मयिधरो महाभागो वेगमागवितासनः उद्भवक्षिपणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गोनगवः व्यवसायवस्थानसंस्थानः स्थानदोध्रुवः परति परमस्पष्टतुष्टपुष्टसवेक्षणः राम विराम विराजो मार्गो नेयो न्योनः विरह शक्तिमतां श्रेष्ठो धर्मधर्मोत्तमः वैकुण्ठः पुरुषः प्राणदः प्राणदपतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुधसजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्राम विश्वदक्षिणः विस्तारः स्थावरस्थानुप्रमाणमिजमव्ययम् अर्थो नर्थो महाकाशो महाभोगो महाधनः अनिर्बन्नस्तभिस्तधुर्मयोपो महामकः नक्षत्र निमिनक्षत्री क्षम ख्याम समीहनः यज्ञयजस्य कृतः सत्रं सतागतिः सर्वदर्शिमुतात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्म सुखः ससुहदश्रु मनोहरोजितो क्रोधो वीरबाहुवितारणः स्वापनः स्वापसो व्यापी नैकात्मनैककर्मकृत् वश्चरो वश्चरो रत्नगर्भो धनेश्वरः धर्मधर्मी सत्क्षरक्षरमत्मम् अभिज्ञाता सहस्रताता कुतलक्षणः गवस्तिनेमि स्वस्ति स सिंहभूतमहेश्वरः आदिदेवो महादेवो देवेशो देवबुद्गुरुः उत्तरो विदगुप्ता ज्ञानगम्य पुरातनः शरीरबुद्भोक्ता कपीन्द्रभुरिदक्षिणः सोमोत्तमः सोमपुरजित् पुरुषोत्तमः विनयो जय सत्यसन्धः सदापतिः जीव विजयिता साक्षी मुकुन्दविक्रमः अमानधात्मा महादशन्तकः अजो महायशोभावितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मतिविक्रमः महर्षिकपराचर्कृताङ्गमेदिनीपतिः त्रिपदाख्य महाशृङ्कृतान्तकृत् महावराह गोविन्द सुसेनाङ्गदी गुह्य गोवीर गोहन गुप्तचक्रगदाधरः वेदः संगोजितः कृष्ण दृढः सङ्कर्षणचितः वरुणो वारुणो वृक्षः पुष्पराख्य महामनाः भगवान् भगहानन्दी वनमाळी हलायुधः आदित्य ज्योतिरादित्यः शैवतत्तमः स्वदन्ना कन्नराधनो द्रविणप्रदः दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिनिजः त्रिसामा सामग साम निर्माणं भेषजं विषग् सन्नासकुच्छमः शान्तो निष्ठा शान्तिपरायणं सुवाङ्गशान्तिदष्टाकुमुदकबलेशयः गोहितगोपितगुप्ता वृषभास वृषप्रियः अनिर्वर्तिन्भूतात्मा संक्षेप्ता किमुच्चवः श्रीवत्सवख्या श्रीवासः श्रीपति श्रीमताम्बरः श्रीधर श्रीश श्रीनिवासः श्रीनिधि श्रीवावनः श्रीधर श्रीकर श्रेयां श्रीमान् लोकतश्रयः सकसङ्गस्थानन्दजन्दज्योति गणेश्वरः विजितात्मा विदेहात्मा सत्यकृतिसंशयः उदीर्ण सर्वदुष्निश शाश्वतस्थिरः भूषयो भूषण भूतिशोकशोकनाशनः अर्चिस्नानच्युतः कुम्भ विश्वधात्मा विशोधनः अनिरुद्ध प्रतिरथ प्रद्युम्न कालनेमिन्यः विरह सौरीसुरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरिः कामदेव कामबाणः कामिकान्तकृतागमः अनिर्देश्य बभूव विष्णुः वीरनन्तो धनञ्जयः ब्रह्मण्य ब्रह्मकृद्ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्म महाकर्मा महातेज महारगः महाकर्तु जगमहाज्ञो महाभिः सभ्यस्वप्रियस्तोत्रं स्तुतिरणप्रियः पुण्यपुरयिता पुण्यपूर्ण्यकीर्तिरामयः मनस्सुधर वसुप्रदः वसुप्रदो वसुदेव वसुमनाभिः सद्गति सत्कृति सत्ता सद्बुद्धि सत्परायणः सुरसेनादुश्रेष्ठ सन्निवास सुयामुनः भूतवास वासुदेव सर्वासनमदनः दर्पहा दर्पदो दुप्त दुर्धपराजितः विश्वमूर्तिर्महामूर्तिमूर्तिर्मूर्तिमान् अनेकमूर्तिव्यक्तशतमूर्तिशताननः एकोनैकसवः कः किं व्यक्तमुत्तमं ज्ञानबन्धुलोकनाथ माधवतवश्चलः सुवर्णवर्णो हेमाङ्गवर्णाङ्गदी विरहाज्म शून्य गोतासश्चलः अमानि मानदो मान्य लोकोसामिति लोकधृत् सुमेधा मेधोधन्य सत्यमेधा धराधरः तेजभूसुतिधरः सर्वसत्रामरः प्रगनिग्रहो व्यग्रो नैकशृङ्ग गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्चतुर्गतिः चतुरात्मा चतुर्बाहु चतुर्विवेकपात समावर्तनिवृतात्मा दुर्जय दुरविक्रमः दुर्लभो दुर्गमो दुर्ग दुरवास दुर्हारिहा शुभाङ्गलोकसारङ्गः सन्दवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दरः सुन्दररत्नाभसुलोचनः अर्को वाजसन शृङ्गी जयन्त सर्वविजयी सुवर्णमद्रक्षभ सर्ववागीश्वरेश्वरः महार्दो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दर कुन्दपर्जनः पावनलः अमृतामवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजितापनः नैक्रोधातुमत्रासमुदितनः सहस्राय सप्तजीवा सप्तधा सप्तवाहनः अमृतानुगचिन्त्यो भयकृत भयनाशनः अणुर्बृहत्सुलकुश वृणवति महान् अद्भुत साद्वत सास्य प्रागवंश वंशवर्धनः भारगुत्कथितो योगी योगी सर्वकामदः आश्रम श्रवण ख्याम सुवर्ण वायुवाहनः धनुर्वरो धनुर्धरो दण्डो दमयितादमः अपराजित सर्वस्वनियन्ता नियमयमः सत्यवान् सत्तिक सत्य सत्यधर्मपरायणः अभिप्राय प्रियाय प्रियकृत प्रतिवर्धनः। विहाय सद्गति ज्योतिः सुरुचिन्नमद्विभुः रविविरोचन सूर्य सविता रविलोचनः अनन्तरूपता सुखोदनैकगजरः अनिर्वन्नी सदामर्षि लोकाधिष्ठानमद्वः सनातनातमः कपिलः कपिरप्पयः स्वस्ति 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 स्वस्तिकर्णः रौद्रकुण्डलिचक्री विक्रमादशासनः शतगति सत्सहसशिरः सर्वरिकरः अक्रूरपेशलो दक्षिणाङ्गमणाम्बरः विद्युत्तम वितभय पुण्यश्रवणकीर्तनः उत्तरणो दुष्पर्या पुण्यदुःस्वप्ननाशनः विरहारक्षणो शान्तो जीवनपर्यवस्थितः अनन्तरूपः चतुरस्व गभीरात्मा विदेशो विदेशो दिशः अनादिनुभुवः लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्म जन्म भीम भीम पराक्रमः अदानिलो धाता पुष्पः सपदागरः उद्गः प्रभुताचर प्रणन्द प्रणपणः प्रमाण पाणिलः प्राणभूत प्राणजीवनः तत्त्वतवेतात्मा जन्म मृत्यु जरादिगः भुव सुस्तार सविता प्रपितामहः यज्ञ जग् यज्ञ यज्ञवाहनः यज्ञभुज यज्ञगुज यज्ञ यज्ञभुज यज्ञ साधनः यज्ञातकुज यज्ञमुन्गन्मन्नदैव च आत्मयोनि स्वयं जात वैखान सामगायनः देवकीनन्दनः स्रष्टा क्षितिश पापनाशनः शङ्खबन्धे चक्रे शङ्खधन्ना गदाधरः रथाङ्गपाणिरक्ष्य सर्वप्रणायुधः सर्वप्रणायुध ओं नमः इति। वनमालिगति शङ्खी चक्री च नन्दकी श्रीमन्नारायण विष्णु वासुदेव रक्ष्यतु। वनमालिगति शङ्खी चक्री च नन्दकी श्रीमन्नारायण विष्णु वासुदेव रक्ष्यतु। वनमालिगति शङ्खी चक्री च नन्दकी श्रीमन्नारायण विष्णु वासुदेव रक्ष्यतु। फलश्रुतिः इतिदं कीर्तनस्य केशवस्य महात्मना नाम्नां सहस्रं दिव्यनामस्य न प्रकीर्तितं य इदं शृणुयात् जस्वापि परिकीर्तयेत् नाशो आपनुयात् किञ्चित् सुमात्र च मानव वेदान्तो ब्राह्मणः स्यात् क्षेत्रे विजयी भवेत् वैश्वधन समृद्ध सुखात् सुखमाप्नुयात् धर्मार्थी वाप्नुयात् धर्मार्थितार्थवाप्नुयात् कामना वाप्नुयात् कामी प्रजार्थी वाप्नुयात् प्रजात् भक्तिमान् यः सत्त्वताय सच्युतमानसः सहस्रं वासुदेवस्य नाम्नामतीत परिकीर्तयेत् यशः वाप्नोति गुणं ज्ञातिप्रधानेव च अचलां श्रियमाप्नोति श्रेयमाप्नोत्तमं नाभयं क्वचिन पुने वीर्यं तेजश्च बन्दति भवत्य रोगद्युतिमान् बलरूपगुणान्वितः रोगात् मुच्यते बद्धो मुच्यते बन्धनात् भयान्मुच्यते मुच्यतापनापदः दुर्गादनतः पुरुषोत्तमं स्थावना श्रीश्रीनित्यं भक्तिसमन्वितः वासुदेवाश्रयमर्त्य वासुदेवपरायण सर्वपापसुधात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानां सुमुद्यते क्वचित् जन्म मृत्यु जरावादि भयं नैव प्रजायते। इमं स्तव ध्यान श्रद्धा भक्ति समन्वितः जत सुख शांति श्रीदूति स्तुतिभिः नाकदोचमाश्चर्य नालोमासुमतिः भवन्ति कुत पुण्यानां भक्तानां पुरुषोत्तमे द्योस चन्द्रागनक्षत्रं खं दिशो वर्मदिति वासुदेवस्य वीर्णदूतनानि महात्मनः ससुरास गन्धर्वं राक्षसं जगदेशे वर्तते तं कृष्णस्य चराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवमनुक्षेत्र क्षेत्र एव च सर्वगमनाचारः प्रथम परिकल्पते आचार प्रभाव धर्म धर्मस्य प्रभुरच्युतः ऋषय पितरो देवा महावतान दातभः जंगवाजं देवं जगन्नारायण भवं योग ज्ञानं तथा सांख्यं विद्याशिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमितं सर्वं जनार्दनात् एको विष्णुमद्भुतं पृथक् भूतानगेशः त्रिलोकान् व्याप्य भूतात्मा उङ्गते विश्वविवाह इमं स्तवं भगवतो विष्णुवासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयं प्राप्तुं सुखानि च विश्वमजं देवं जगत प्रभाप्यं भजन्ति पुष्कराकं न ते जानति प्रभावं न ते जानति प्रभावम् ओं नमः इति। अर्जुनोवाच पद्मपत्र विशालाख्य पद्मनाभ सुरोत्तमः भक्तानां रक्तानां तत्र भव जनार्दनः। श्रीभगवानुवाच यो मां नाम शिश्रनं सुतमहति पाण्डव सोऽहमेकेन श्लोकेन स्तयेव न संशय तयेव न संशय ओं नमः इति। व्यासोवाच वासनात् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमस्तुते वासुदेव नमस्तुते ओं नमः इति। पार्वत्योवाच केनोपायेन लघुना विष्णुनाम सहस्रकं पठ्यते पण्डितनित्यं स्तुतमिच्छामहं प्रभो। ईश्वरोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे राम मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे राम मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने राम नाम वरानने ओं नमः इति। ब्रह्मोवाच नमस्तनाय सहस्रमूर्तये सहस्रपादाखिस्रबाहिवे सहस्रनामपुरुषाय शाश्वते सहस्रकोटिगुधारिणे नमः सहस्रकोटिगुधारिणे नमः ओं नमः इति। संजय उवाच यत्र जोगेश्वर कृष्णः यत्र पार्थ धनुर्धरः तत्र श्रीविजयो दूति ध्रुव नीतिं मम। श्रीभगवानुवाच अनन्यसिद्धयो मां ये जनाः पायपास्यते तेषां निक्तः भक्तानां योगक्षेमं भवाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मस्थापनार्थाय सम्भवामि युगे युगे। आर्तविषणाः शीतलाश्च विताः घोरेषु च व्याधिषु वर्धमानाः कीर्तनस्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति कायेन वाचा मनस्यैव बुद्ध्यात्मना प्रकृते स्वभावत् करोमि यत् सकलं परस्मै नारायणायति समर्पयामि। ओम इति श्री महाभारते सह साहितायां वैशायनी शाश्वतपर्वाणि श्री भीष्म युधिष्ठिर संवादे श्री विष्णु सहस्रनाम स्तोत्रम संपूर्णम। हरि ओम तत्सत्।